எப்படி இந்த காலேஜ் யூனிவர்சிட்டியில் செமினார்கள்லாம் நடத்துகிறாளோ அது மாதிரி நிறைய சபைகள்லாம் நடத்தி நிறைய ரிசர்ச் எல்லாம் பண்ணி வேதங்கள் நமக்காக வந்திருக்கு. வேதாகா சர்வஹிதார்த்தாய, அந்த வேதங்களை சரியான முறையில் பாதுகாத்து வித்யை ரட்சிப்போம், வித்வான்களை போஷிப்போங்கிற நல்ல உத்தேசத்தோடு இந்த காரியக்கிரமங்கள் மேன்மேலும் வருஷா வருஷம் ஒவ்வொரு ப்ரோக்ராம் இது மாதிரி செலக்ட் பண்ணி எடுத்துட்டு இந்த ரிக்வேத பிரச்சாரம் வேத பிரச்சாரம்காக எல்லாரும் சேர்ந்து வேலை பண்ணி எந்த ஒரு உத்தேசத்துக்காக பெரியவா அந்த காலத்தில் 17 ரூபாயிலேருந்து ஆரம்பித்து நட்சத்திர காணிக்கைன்னு ஆரம்பித்து அவளுக்கெல்லாம் பிரசாதங்கள்லாம் அமைச்சு அப்படி ஒரு சமுதாய இயக்கமாக இதை பண்ண. அதனால எல்லாரும் ஈடுபட்டுக்கணும், அதில் எல்லாரும் ஈடுபட்டுக்கணுங்கிறது தான் ஆஸ்திகா. எல்லாருமே இந்த வேத வித்தியை வளர்க்கறதுல, சாஸ்திர வித்தியை வளர்க்கறதுல ஈடுபடணும். ஹர ஹர நம பார்வதி பதயே ஹர ஹர மகாதேவ. अथ चतुर्थाष्टके पंचमोऽध्यायः। ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। त्वं हि क्षयितावत् क्षयितावद्यशाः क्षयितावदिति क्षयितावद् दिशोऽग्ने अग्ने मित्रः मित्रो न पत्यासे पत्यास इति पत्यासे। त्वं विचर्षणे विचर्षणे श्रवाः विचर्षणयते विचर्षणे श्रवो वसो वसो पुष्टिं वसो इति वसो पुष्टिं न पुष्यसि पुष्यसीति पुष्यसि। त्वां हि स्माचर्षणयोः चर्षणयो यज्ञेभिः यज्ञेभिर्गीर्भिः गीर्भिरीळहते गीर्भिरिति गीर्भिः ईळहतगितीळहते। त्वां वाजी वाजी याति यात्यवृगः अवृगो रजस्तुः रजस्तुर्विश्वदर्शनिः रजस्तुरिति रजः तुः विश्वदर्शनिरिति विश्वदर्शनिः। सजोषस्त्वा सजोषगिति सजोषः। त्वादिवः दिवो नराः नरो यज्ञस्य यज्ञस्य केतुं केतुमिन्धते इन्धत इति इन्धते। यद्धा हस्यः स्यमानुषः मानुषो जनाः जनः सुम्नायुः सुम्नायुर्जुह्वे सुम्नयुरिति सुम्नायुः जुह्वे अध्वरे अध्वर इत्यध्वरे। पृथद्यः यस्ते ते सुदानवे सुदानवे धिया सुदानवगिति सुदानवे धिया मर्ताः मर्तः शशमहते शशमातजति शशमहते। ऊतीशः सबृहतः बृहतो दिवः दिवो द्विषः दिशो अंहः अंहो न तरति तरतीति तरति। समिधायः समिधेति संविधा यस्ते त आहूतिम् आहूतिम् निषेतिम् आहूतिमित्याहूतिम् निषेतिम् मर्त्याः निषेतिमिति निषेतिम् मर्त्यो नशहते नशदिति नशहते। वयावन्तम् सः वयावन्तमिति वयावन्तम् स पुष्यते पुष्यति क्षयम् क्षयमग्ने अग्ने शतायुषम् शतायुषमिति शता आयुषम्। तेषस्ते ते धूमः धूमरन्पति रन्पति दिवि दिविषन् सञ्शुक्रः शुक्र आतहतः आतातजित्यातहतः सूरो न
हि द्युता द्युता त्वं कृपा पावक रोचहसे रोचस इति रोचहसे अधा हि विक्ष्वीड्याः ईड्योऽसि असि प्रियो नाः नो अतिथिरित्यतिथिः रण्वः पुरी इव जोर्याः पुरी इवेति पुरी इव जोर्यः सोनुर्न त्रययाय्याः त्रययाय इति त्रययाय्याः क्रत्वा हि द्रोणे अज्यसे अग्ने वाजी न कृत्य इति कृत्याः परिज्मेव स्वधा परिज्मेवेति परिज्मा इव स्वधा गजाः गजोत्याः अत्यो नः वार्यः शिशुरिति शिशोः त्वान्त्याचीत् चिदच्युत अच्युताग्ने पशुर्न यपासजिति जपासे धामा आह हयत् यत्ते ते अजरवना वृश्चन्ति शिक्वास इति शिक्वासः वेशिह्यद्भरीयतामग्ने दमे विशामिति विशाम् समृधो विष्पते समृधजते समृधाः विष्पते कृणुजुषस्व हव्यमङ्गिरः अंगिर इत्यङ्गिरः अच्छानः नो मित्रमहो मित्रमः यति मित्रमहः देवानग्ने वोचः सुपतिम् रोदस्योः सुपतिमिति सुमतिम् रोदस्योरिति रोदस्योः वीहि स्वस्तिम् सुक्षितिम् दिवः सुक्षितिमिति सुक्षितिम् दिवो नृन् दिशो अम्हा अंसि दुरिता तहरेम दुरितेति दुहिता तरेमता तरेम तवावसा तरेमेति तरेम अग्ने सह सक्षे चेषत् तपाः ऋतपार्तेजाः ऋतपायत्युतपाः ऋतेजा यत्युतेजाः उरुज्योतिः ज्योतिर्नशते देवयुष्टे देवयुरिति देवयुः तगिति ते यन्त्वं मित्रेण वरुणः सदोषा देव सदोषा इति सा दोषाः देवपासि त्यजसा मर्तमंहाः इत्यंहाः ईजे यज्ञेभिः शमेभिर्दधत्वा राजाग्नये त्रिधत्वा राज अग्नये ददाशेति ददाश एवाचन तं यशसामजुष्टिः अजुष्टिर्न नाम्हाः अंहो मर्तं नशते न प्रतृप्तिः प्रतृप्तिरिति प्रतृप्तिः सूरो न यस्य दृशतिरारेपाः रेपा भीमा यदेति शुचतस्ते आधीः धीर्विधीः हेषस्वरः शुरुधो अयमक्तोः कुत्र चिद्रन्वः रन्वोपासतिः वसतिर्वनेजाः वनेजा इति वनेजाः दिग्वञ्चित् चिदेम महि वर्पाः वर्पो अस्य भसदश्वाः अश्वो न यमसान आसेत्यासा विजेहमानः
विजेहमानयति विजेहमानः परशुर्न न जिह्वां द्रविः द्रविर्न द्रावयति द्रावयति दारु द्रवयति द्रवयति दारुधक्षहते धक्षति धक्षहते स इदस्ते एव अस्ते एव प्रति अस्ते वेत्यस्ता इव प्रतिधात् धादशिष्यन् अशिष्यन् शिशीत शिशीत तेजाः तेजोजसः अयासो न धारामिति धाराम् चित्रध्राजतिररतिः चित्रध्राजतिरिति चित्रध्राजतिः अरतिर्यः यो अक्तोः अक्तोर्वेः वेर्न न दृषद्वा रघुपत्मः जम्हाः दृषद्वेति दृषद्वा रघुपत्मा जम्हाचिति रघुपत्म जम्हाः स ईं रेभः रेभो न प्रतिवस्ते वस्त उस्राः शोचिषा रारपीति मित्रमाहाः ररपीतीति ररपीति मित्रमाः इति मित्रमाहाः न क्लयः ययीमरुषः अरुषो यः यो दिवा नृणमर्त्यः अमर्त्यो अरुषः अरुषो यः यो दिवा नृणति नृण दिवो न यस्य विधतो नवीनोत् वृषा रुक्षः ओषधीषु नूनोदिति नूनोत् घृणान न यः यो ध्रजसा पद्मनायन् यन्नारोदसी रोदसी वसूना रोदसी इति रोदसी वसूनादम् दम् सुपत्नी इति सुपत्नी धायोभिर्विधायाभिः वायः यो युज्येभिरर्कैः अर्कैर्विद्युत् विद्युन्न विद्युदिति विद्युत् नदः विद्योत् स्वेभिः शुष्मैरिति शुष्मैः शब्दो वायः यो मरुताम् रक्षार्भुः रुहुर्न त्वेषः त्वेषो राभसानः रभसानो अद्योदित्यद्योत् यथा आहोतः होतर्मनुषः मनुषो देवता आता यज्ञेभिः देवता तेति देवता आता यज्ञेभिः सूनो सहसः सूनो इति सूनो सहसो यजासीति यजासि येवानाः नो अद्य समना सहमानान् समानानुषन् उषन्नग्ने अग्नौषतः उषतो यक्षि देवानिति देवान् सनाः नो विभावा चक्षणीः विभावेति विभावा चक्षणिर्न न वस्तोरग्निः अग्निर्वन्दारुवेद्याः वेद्यश्चनाः धादिति धात् विश्वायुर्यः विश्वाजिति विश्वा आयुः यो अमृतो मर्त्येषु उषर्भुदित्युषः भूततिथिः अतिथिर्जातवेदाः जातवेदा इति जातवेदाः द्यावो न पनजन्त्यभ्वम् भासांसि वस्ते सूर्याः सूर्यो न शुक्रः शुक्र इति शुक्रः वीयः य इनोत्यजरः अजरः पावकः पावकोष्णस्य चिच्छिष्णथत् शिष्णथत् पूर्व्याणीति पूर्व्याणि वद्माहि सूनो असि सूनो इति सूनो अस्यात्मसद्वा चक्रे आत्मसद्वेत्यत्मसद्वा चक्रे अग्निः
अग्निर्जनुषा जनुषाज्म अज्मान्नम् अन्नमित्यन्नम् सत्त्वम् त्वन्नाः न ऊर्जसने ऊर्जसन ऊर्जम् ऊर्जसन यद्योर्जसने ऊर्जम् धाः धाराजे एव राजे एव जेः राजे वेति राजा इव जेरवृके अवृके क्षेषि क्षेष्यन्तः अन्तरित्यन्तः निदिक्तियः निदिक्तीति निदिक्ति यो वा आरणम् वारणमन्नम् अन्नमत्ति अत्ति वायुः वायुर्न न राष्ट्री राष्ट्र्यति अत्येति ये त्यक्तून् अक्तूनित्यक्तून् तुर्यामयः यस्ते त आदिशामराहतीः आदिशामित्यादिशाम् अरादीरत्याः अत्यो न हृताः हृतः पतहतः पतहतः परिहृत् परिहृदिति परिहृत् आसूर्याः सूर्यो न भानुमद्भिः भानुमद्भिरर्कैः भानुमद्भिरिति भानुमद्भिः अर्कैरग्ने अग्ने ततन्थ ततन्थ रोदसी रोदसीवि रोदसी इति रोदसी विभासा भासेति भासा चित्रो नयत् नयत्परि परितमांसि तमांस्यक्तः अक्तः शोचिषा पद्मन् पद्मन्नौषिधः औषिजो न दीजन् दीजन्निति दीजन् त्वां हि मन्द्रदहमम् मन्द्रदममर्कशोकैः मन्द्रदममिति मन्द्रदहमम् अर्कशोकैर्वा वृमहे अर्कशोकैरित्यर्कशोकैः वृमहे मही महीनः न श्रोषि श्रोष्यग्ने अग्न इत्यग्ने इन्द्रन्न न त्वा शवसा देवता देवता वायुम् वायुम् गृह्णन्ति गृह्णन्ति राधसा राधसा नृतहमाः नृतहमा इति नृतहमाः नूनाः नो अग्ने अग्ने वृकेभिः अवृकेभिः स्वस्ति स्वस्ति वेशी वेशी राजः राजः पथिभिः पतिभिः पर्षि पतिभिरिति पथिभिः पर्ष्यंहाः अंहयत्यंहाः तासूरिभ्यः सूरिभ्यो गृणते सूरिभ्यजति सूरिभ्यः गृणते रासि रासि सुम्नम् सुम्नम् मदे एम शतहीमाः शतहीमाः सुवीराः शतहीमा इति शतहीमाः सुवीरा इति सुवीराः उवेवाः वस्सूनम् सूनम् सह सो युवानमद्रोघवाचम् अद्रोघवाचम् मतिभिः अद्रोघवाचमित्यद्रोघवाचम् मतिभिर्यविष्ठम् मतिभिरिति मतिभिः यविष्ठमिति यविष्ठम् इन्वहति इन्वाति द्रवीणानि प्रचेताः प्रचेता विश्ववाहाराणि प्रचेता इति प्रचेताः विश्ववाहाराणि पुरुवाराः विश्ववाहाराणीति विश्ववाहाराणि पुरुवारो अधृग् पुरुवार इति पुरुवाराः अधृगित्यधृग् द्वे वसूनि द्वे इति द्वे वसूनि पुर्वणीका पुर्वणीक होतः पुर्वणीकेति पुर्वणीका होतद्दोषा दोषा वस्तोः वस्तोरेरीरे येरीरे ईरिरे यज्ञया आसः यज्ञया आसगिति यज्ञया आसः क्षामे एव विश्वा क्षामे वेदि क्षाम इव विश्वा भुवनानि भुवनानि यस्मिन् सं सौभागानि सौभागानि दधिरे दधिरे पावके पावक इति पावके त्वं विक्षु प्रतिवाह प्रतिवः सीदः प्रतिभयति प्रतिवाह सीद आसु आसु क्रत्वा रथीः रथीराभवः अभवो वार्याणामिति वार्याणाम् अत इनोषि विधते चिकित्वः चिकित्वो व्यानुषक
आणुषज्जातवेदः जातवेदो वसोऽनि जातवेदगिति जातवेदः वसोनीति वसोऽनि योनाः नः सनुत्यः सनुत्यो अभिदासहत् अभिदासहदग्ने अभिदासदित्यभिदासहत् अग्नेयः यो अन्तःरः अन्तःरो मित्रमहः मित्रमहो वनुष्यात् मित्रमः इति मित्रमहः वनुष्यादिति वनुष्यात् तमजरेभिः अजरेभिर्वृषाभिः वृषाभिस्तव वृषाभिरिति वृषभिः तव स्वैः स्वैस्तव तपा तपिष्ठ तपिष्ठ तपसा तपसा तपस्वान् तपस्वानिति तपस्वान् यस्ते ते यज्ञेन यज्ञेन समिधाः समिधायः समिधेति साम्यधाः यवुक्थैः उक्थैरर्केभिः अर्केभिः सूनो सूनो सहसः सूनो इति सूनो सहसो ददा आशदिति ददा आशत् समत्ये एषो मत्ये एष्वमृत अमृतप्रचेताः प्रचेता राजा प्रचेता इति प्रचेताः राजा द्युम्नेन श्रवासा श्रवासा विभाति भातीति भाति सतत् तत्कृधि कृधिषितः इषितस्तूयम् तूयहमग्ने अग्ने स्पृधाः स्पृधो बारस्व बारस्व सहसा सहसा सहस्वान् सहस्वानिति सहस्वान् यच्छस्यते शस्यसे द्युभिः द्युभिरक्तः द्युभिरिद्युभिः अक्तो वचोभिः वचोभिस्तत् वचोभिरिति वचाभिः तज्जुहुषस्व जुषस्व जरितुः जरितुर्घोषि घोषि मन्म मन्मेति मन्म अस्यामतम् तम् कामम् काममग्ने अग्ने तव तवोति ऊति अस्याम अस्याम रयिम् रयिम् रयिवः रयिवः सुवीरम् रयिव इति रयिवः सुवीरमिति सुवीरम् अस्याम वाजम् अभिवाजयन्तः वाजयन्तोऽस्याम अस्यामद्युम्नम् द्युम्नमजर अजराजरम् अजरन्ते तगिति ते प्रणव्यसा नव्यसा सहसः सहसः सूनुम् अच्छा आयज्ञेन यज्ञेन गातुमवाह अवा इच्छमानः इच्छमान इति इच्छमानः वृश्चद्वानम् कृष्णया आमम् वृश्चद्वानमिति वृश्चद्वानम् कृष्णया आमम् वृषन्तम् कृष्णया आममिति कृष्णया आमम् वृषन्तम् वीति होतारम् दिव्यम् जिगाति जिगातीति जिगाति सश्वीतानः श्वितानस्तन्यतुः तन्यतो रोचनस्थाः रोचनस्था अजरेभिः रोचनस्था इति रोचनस्थाः अजरेभिर्नानहदद्भिः नानदद्भिर्यविष्ठः नानहदद्भिरिति नानहदद्भिः यविष्ठ इति यविष्ठः यः पावकः पावकः पुरुतमाः पुरुतमः पुरोनि पुरुतमयते पुरुतमाः पुरोनि पृथोनि पृथोन्यग्निः अग्निरनुजाति अनुजाति भर्वन् अनुजातीत्यानुजाति भर्वन्निति भर्वन् विते ते विश्वगे विश्वग्वातः जूतासः वातजूतासो अग्ने वातजूतासगिति वातजूतासः अग्ने भामा आसः भामा आसः शुचे शुचे शुचायः शुचायश्चरन्ति चरन्तीति चरन्ति तुविम् रक्षासो दिव्याः तुविम् रक्षासगिति तुविम् रक्षासाः दिव्या नवग्वाः नवग्वा वनाः नवग्वा इति नवग्वाः वनाः वनन्ति वनन्ति धृषता धृषता रुजन्ताः रुजन्त इति रुजन्ताः ये ते शुक्रासाः शुक्रासः शुचायः शुचायः शुचिष्मः शुचिष्मः क्षाम् वपन्ति विषहितासः विषहितासो अश्वाः विषहितास इति विषहितासः
अश्वा इत्यश्वाः अध भ्रमः भ्रमस्ते त उर्विया विभाति भाति यातयामानः यातयामानो अधि सानु पृष्णेरिति पृष्णेः अथ जिह्वा पापतीति प्रवृष्णाः कृष्णो गोषु युधो न गोषु युधयति गोषु युधाः नाशनीः अशनिः सृजानेति सृजाना शूरस्येव प्रसिद्धिः शूरस्येवेति शूरस्य इव प्रसिद्धिः क्षातिः प्रसिद्धिरिति प्रसिद्धिः क्षातिरग्नेः अग्नेर्दुर्वर्तुः दुर्वर्तुर्भीमः दुर्वर्तुरिति दुर्वर्तुः भीमो दहयते वनानीति वनानि भानुना पार्थिवानि त्रजांसि महस्तोदस्य धृषता ततन्थेति ततन्थ बाधस्वाप भया सह ओभिः सह ओभिरिति सहाभिः स्पृधो वनुष्यान् वनुषोनि निजोर्वा जूर्वेति जूर्वा चित्रं चितयन्तमस्मे चित्रक्षत्र अस्मे इत्यस्मे चित्रक्षत्रतहमं चित्रक्षत्रेति चित्रतहमं चित्रतहममिति चित्रतहमं वयोधामिति वजहाधाम् चन्द्रं रयिं पुरुवीरं पुरुवीरमिति पुरुवीरं बृहन्तं चन्द्राभिर्गृणते युवस्वेति युवस्व मूर्धानं दिवो आरतिं पृथिव्याः वैश्वानरमृते ऋत आजातं जातमग्निमित्यग्निं कविं सम्राजमतिथिं सम्राटपिति सम्राटम् अतिथिं पात्रं जनयन्त देवा इति देवाः नाभिः यज्ञानां सदनं रयीनां आहावमित्याहावम् सन्नहवन्त नवन्तेति नवन्त वैश्वानरं रथ्यमध्वराणां यज्ञस्य केतुं जनयन्त देवा इति देवाः त्वद्विप्राः विप्रो जायते वाज्यग्ने अग्ने त्वद्वीरासाः वीरासो अभिमातिसः इत्यभिमातिसः वैश्वानरत्वं तमस्मासु देहि वसूनि राजन् स्पृहयायानीति स्पृहयायानि वां विश्वे अमृतजायमानं शिशुन्न न देवा सन्नहवन्ते नवन्त इति नवन्ते तव क्रतोभिरमृतत्वमिति क्रतुभिः अमृतत्वमायन् अमृतत्वमित्यमृतत्वम् आयन् वैश्वानरजत् यत्पित्रोरदीदेः अदीदेरित्यदीदेः वैश्वानर तव तानि व्रतानि महान्यग्ने अग्ने नकैः नकितादाधर्ष दधर्षेतीदधर्ष यज्जायमानः पित्रोरुपस्थे विन्दः
उपस्थयत्युपास्थे अविन्दः केतुम् वयुनेषु वयुनेष्वह्नः अह्नामित्यह्नाम् वैश्वानरस्य विमीतानि चक्षसा विमीतानि दिविमीतानि चक्षसा सानूनि दिवः दिवो अमृतस्य केतुनेति केतुना तस्येत् इदु विश्वा ॐ यत्यो विश्वा भुवनाधि वयायीव रुरुः वया इवेति वयाः इव रुरुः सप्त विसृहजते विसृहाः वीयः यो रजांस्यमीमीत अमीमीत सुक्रतुर्वैश्वानरः सुक्रतुरिति सुक्रतुः वैश्वानरो विदिवः दिवो रोचना कविरिति कविः पर्यः यो विश्वा भुवानानि पप्रथे दब्धः अदब्धो गोपा अमृतस्य रक्षितेति रक्षिता वृक्षस्य वृष्णो अरुषस्य नो सहाः सह नुवो ओचम् विदथा जातवे एतसजति जातवे एतसः वैश्वानराय मतिः मतिर्नव्यासी शुचिः सोमा इव पवते सोमा इवेति सोमाः इव पवते चारुरग्नये अग्नय इत्यग्नये स जायमानः परमे व्योमणिव्रतान्यग्निः अग्निर्व्रतपाः व्रतपा रक्षत व्रतपा इति व्रतपाः अरक्षतेत्यरक्षत या अमिमीत सुक्रतुर्वैश्वानरः सुक्रतुरिति सुक्रतुः वैश्वानरो महिना नाकमस्पृशदित्यस्पृशत् यस्तप्नात् रोदसी मित्रः रोदसी इति रोदसी मित्रो अन्तर्वावद् कृणोत् अन्तर्वावदित्यन्तः वावहत् अकृणोत् ज्योतिषा तम इति तमाः चर्माणीव धिषणे चर्माणि इवेति चर्माणि इव धिषणे अवर्तयत् धिषणे इति धिषणे अवर्तयद्वैश्वानरो विश्वमधत्त वृष्ण्यमिति वृष्ण्यम् अपामुपस्थे महिषाः उपस्थजित्युपस्थे महिषा अगृह्णत विशो राजानमुपहतस्थुः ऋग्मिजम् आदूतः दूतो अग्निमाभरत् विवस्वादो वैश्वानरम् मातरिष्वा परापतजते परापताः युगे विदध्यम् युगे विदध्यम् गृणद्भ्योऽग्ने गृणद्भ्यः अग्ने रयम् यशसम् देहि नव्यासीमिति नव्यासीम् भव्येव राजन् भव्येवेति भव्या इव राजन्नघशं समदर अघशं समित्यघशं अदरनीचानि निवृश्च वनिनन्न न तेजसा तेजसेतु तेजसा अस्माकमग्ने मघवत्सुधारयानामि अनामि क्षत्रमदरम् सुवीर्यमिति सुवीर्यम् वयम् च जयेम शतिनम् सहस्रिणम् वैश्वानरवाजमग्ने तव तपोतिभिः ऊतिभिरित्यूतिभिः
अलब्धेभिस्तव तव गोपाभिः गोपाभिरिष्टे इष्टेऽस्माकम् अस्माकं पाहि पाहि त्रिषधस्थ त्रिषधस्थेन त्रिसहस्थ सूरीनिति सूरीन् रक्षा च नः नो ददुषां शर्धाः श्रद्धो अग्ने अग्ने वैश्वानर प्रच तारीः तारीस्तवानः स्तवान इति स्तवानः अहश्च अहरित्यहाः च कृष्णमहाः अहरर्जूनम् अर्जुनं च विवर्तेते वर्तेते रजासि वर्तेते इति वर्तेते रजासि वेद्याभिः रजासि इति रजासि वेद्याभिरिति वेद्याभिः वैश्वानरो जायमानो न राजा वा अवा ज्योतिषाग्निः अग्निस्तमांसि तमांसीति तमांसि अहं तन्तुं न विजानामि जानाम्योतुं वोतुं न यं वयन्ति समरे तहमानाः समरयति समरे अतः मानाजित्यतः मानाः कस्य स्वित्पुत्रः पुत्र इह वक्त्वानि परः परो वदात्यपहरेण पित्रेति पित्रा स तन्तुं सः स विजानाति जानात्योतुं वोतुं सः स वक्त्वानि ऋतुथा वहदाति ऋतुथेत्युरुथा वदातीति वदाति चिकेतदमृतस्य गोपा चरन् परः परो अन्येन पश्यन्निति पश्यन् अयं होता प्रथमः पश्यातेमम् इदं ज्योतिरमृतं मर्त्येष्विति मर्त्येषु अयं सः स यज्ञे ध्रुव आनिषत्तः निषत्तो मर्त्यः निषत्त इति निषत्तः अमर्त्यस्तन्वा वर्धमान इति वर्धमानः ध्रुवं ज्योतिर्निहितं दृशये निहितमिति निहितं दृशयेकं मनाः मनोजविष्ठं पतयत्स्वन्तः पतयत्स्विते पतयत्सु अन्तरित्यन्तः विश्वे देवाः समानसः सकेताः समानस इति समानसः सकेता एकं सकेता इति सकेताः एकं क्रतुमभिविजन्ति यन्ति साध्विति साधु विमे मे कर्णा पतयतो विचक्षुः चक्षुर्विदं ज्योतिर्हृदाय आहीतं यत् आहीतमित्याहीतं यदिति यत् विमे मे मनश्चरति दूर आधीः किम् दूर आधीरिति दूरे आधीः किं स्वित् वक्ष्यामि किमुनु ॐ यद्यो ऊमानिष्ये मनुष्य इति मनुष्ये विश्वे देवाः अनमस्यन् धियानास्त्वामग्ने तमसि तस्थिवांसमिति तस्थिवांसम् वैश्वानरो अवतूतये नः नो मर्त्यः अवतूतये नः नजति नः पुरोवाह वो मन्द्रम् दिव्यम् स्वभक्तिम्
सुवृक्तिं प्रायते सुवृक्तिमिति सुवृक्तिं प्रयति यज्ञे प्रयतीति प्रयति यज्ञे अग्निमध्वरे अध्वरे दारिध्वं दरिध्वमिति दरिध्वं पुरमुक्षेभिः उक्षेभिः सह स हि हिनाः नो विभावा स्वध्वरा विभावेति विभावा स्वध्वरा कहरति स्वध्वरेति सु अध्वरा करति जातवेदाः जातवेदा इति जाता वेदाः तमुद्यमः ॐ युवः पुर्वनीका युमयुदिद्युमः पुर्वनीकहोतः पुर्वनीकेति पुरनीका होतरग्ने अग्ने अग्निभिः अग्निभिर्मनुषः अग्निभिरित्यग्निभिः मनुष इधानः इधान इति ईधानः स्तोमय्यं यमस्मै अस्मै ममते एव शूषं ममतेवेति ममता इव शूषं घृतं न शुचि मदजः पवन्ते इति पवन्ते पीपायसः श्रवसा मर्त्येषु यः यो अग्नये ददाश विप्रावुक्थैरित्युक्थैः चित्राभिस्तं तमोतिभिः ऊतिभिश्चित्रशोचिः ऊतिभिरित्योतिभिः चित्रशोचिर्व्रजस्य चित्रशोचिरिति चित्रशोचिः व्रजस्य साता गोमहतो दधाति गोमादयति गोमहतः दधातीति दधाति आयः यः पप्रौ जायमानः पूर्वी दूरे दृशा पूर्वी यत्युर्वी दूरे दृशा भासा दूरे दृशेति दूरे दृशा भासा कृष्णाध्वेति कृष्ण अध्वा अध बहुचित् चित्तमाः तम ऊर्म्य आजा स्थिरः शोचिषा ददृशे पावकयते पावकः नूनाः चित्रं पूर्वाजाभिरूति पुरुवाजाभिः ऊती अग्ने रजिं मघवद्भ्यश्च मघवद्भ्ययते मघवद्भ्यः च देहि ये राधसा श्रवसा चाति अन्यान् सुवीर्येभिश्च सुवीर्येभिरिति सुवीर्येभिः चाभिसन्ति जनानि नितनाहते इमं यज्ञं जनाः जनोधाः धा अग्नौ उषण्यं यन्ते त आसानो जुहुते हविष्मानिति हविष्मान् भरद्वाजेषु दधिषे भरद्वाजेष्विति भरद्वाजेषु दधिषे सुवृक्तिमवीः सुवृक्तिमिति सुवृक्तिम् अवीर्वाजस्य गध्यस्य साताविति सातौ द्वेषांसि नुहि इनिहि वर्धयेलाम् किलाम् मदे एम शतहीमा सुवीराः यदस्वहोतः होतरिषितः इषितो यजीयानग्ने बाधाः बाधो मरुतान्न न प्रयुक्ति आनाः नो मित्रावरुणा नासत्या द्यावा होत्राय पृथिवी वृत्त्याः पृथिवी इति पृथिवी वृत्त्या इति वृत्त्याः त्वं होता मन्द्रतः मोनः मन्द्रतमयति मन्द्रतमः नो अधृगन्तः अन्तर्देवः देवो विदथा मर्त्ये
मर्त्येष्वितिमर्त्येषु वावगजा जुह्वा जुह्वा वह्निः वह्निरासा आसाग्ने अग्ने जटस्व जटस्व तन्वम् तन्वा अन्तव तव स्वामिति स्वा धन्या आचित् चिद्धि हि त्वे त्वे धिषणा त्वे इति त्वे धिषणा वष्टि वष्टि प्रदेवान् देवान् जन्म जन्म गृणते गृणते यदध्यै यदध्या इति यदध्यै वेपिष्ठो अङ्गीरसा अङ्गीरसां यद् यद्धा हविप्राः विप्रो मधु मधुच्छन्दः छन्दो भनाति भनाति रेभः रेभ इष्टौ इष्टाविति इष्टौ अरिज्युदत्सु सुबा आगः अबा आगो विभावा विभावाग्ने विभावेति विभावा आग्ने यजस्व यजस्व रोदासी रोदासी उरुचि रोदासी इति रोदासी उरुचि इत्युरुचि आयुन्न नयम् यन्नमसा नमसा रातः ऊव्या अञ्जन्ति रातः ऊव्या इति रातः ऊव्याः अञ्जन्ति सुप्रजसम् सुप्रजसम् पञ्च सुप्रजसमिति सुप्रजसम् पञ्चजनाः जना इति जनाः वृञ्जेह अयत् यन्नमसा नमसा बर्हिः बर्हिरग्नौ अग्नावजामि अजामि सृक् सृक्घृतवहति घृतवादी सुवृक्तिः कृतवतीति कृतवादी सुवृक्तिरिति सुवृक्तिः अम्यक्षि सद्म सद्म सदाने सदाने पृथिव्याः पृथिव्या अश्राये अश्राय यज्ञः यज्ञः सूर्ये सूर्येण न चक्षुः चक्षुरिति चक्षुः दशस्यानाः अपूर्वणीक पूर्वनीकहोतः पूर्वनीकेति हि पुर अनीक होतद्देवेभिः देवेभिरग्ने अग्ने अग्निभिः अग्निभिरिधानः अग्निभिरित्यग्निभिः इधान इति एधानः राजस्सूद सूनो सहसः सूनो इति सूनो सहसो वावसानाः वावसाना अति उपसाना इति उपसानाः अतिस्रसेम स्रसेम वृजनम् वृजनन्न नाम्हाः अम्हयत्यम्हाः मध्ये होता होता दुरोने दुरोने बर्हिषाः बर्हिषो राट् राळग्निः अग्निस्तोदस्य रोदस्य रोदसी रोदासी यदध्यै रोदासी इति रोदासी यदध्यायति यदध्यै अयं सः स्वसूनुः सोनुः सहातः सहास ऋतावा दूरात् ऋतवेद्युतवा दूरात् सूर्याः सूर्यो न शोचिषा शोचिषा ततान ततानेति ततान आयस्मिन् यस्मिन् त्वे त्वेषु त्वे इति त्वे स्वपागे अपागे यदत्र यदत्र यक्षात् यक्षद्राजन् राजन् सर्वदा आदेव सर्वदा आदेवनो सर्वदा आदेवेति सर्वदा आदा इव मुद्यौः द्यौरिदिद्यौः त्रिशधस्थस्तदरुषाः त्रिशधस्थ इति त्रिशधस्थाः तदरुषो न जम्हाः जम्हो हव्या हव्या मघानि मघानि मानुषा मानुषा यदध्यै यदध्यायति यदध्यै ते ज्येष्ठा यस्य आरतिः आरतिर्वनेराट् वनेराट् तोदः वनेरालिति वनेराट् तोदो अध्वन् अध्वन्न न वृधसानः वृधसानो अद्यौत् अद्योदित्यद्यौत् अद्रोघो न द्राविता द्रविता चेतति चेततित्मन् मन्नमर्त्यः अमर्त्यो वर्त्रः अवर्त्रवोषाधीषु ओषाधीष्वित्योषाधीषु सास्मागेभिः अस्मागेभिरेतरि एतरी न शोषैः शोषैरग्निः अग्निष्टवे स्तवेदमे तम आजातवे एदाः आजातवे एदाः जातवे एदा इति जातवे एदाः
ध्रुवन्नो वन्वन् ध्रुवन्न इति ध्रुवन्नः वन्वन् कृत्वा कृत्वाण नार्वा अर्वोस्रः उस्रः पितेव पितेव जारजायि पितेवेते पिता इव जारजायि यज्ञैः यज्ञैरिते यज्ञैः अधस्म स्मास्य अस्य पणयन्ति पणयन्ति भासाः भासो वृथा वृथा यत् यत्तक्षहत् तक्षहदनुयाति अनुयाति पृथ्वीम् अनुयातीत्यनुयाति पृथ्वीमिति पृथ्वीम् सद्योजः यस्पन्द्रः स्पन्द्रो विशीतः विशीतो धवीयान् विशीत इति विशीतः धवीयान् ऋणः ऋणो न तायुः तायुरति अधिधन्वा धन्वा आराड् रालिते हितात् सत्त्वम् त्वन्नाः नो अर्वन् अर्वन्निराजाः निराजा विश्वेभिः विश्वेभिरग्ने अग्ने अग्निभिः अग्निभिरिधानः अग्निभिरित्यग्निभिः इधानयते धानः वेशीराजः राजो वियासि यासि दुच्छुनाः दुच्छुना मदे एम शतहीमा सुवीराः त्वद्विश्वा विश्वा सुभगा सुभग सौभागानि सुभगेति सुभग सौभागान्यग्ने अग्ने वियन्ति यन्ति वनिनाः वनिनो न भजाः भजा इति भजाः सृष्टिरयः रयर्वाजाः वाजो वृत्रतोर्ये वृत्रतोर्ये दिवः वृत्रतोर्य इति वृत्रतोर्ये दिवो वृष्टिः वृष्टिरीड्याः ईड्यो रीतिः रीतिरपाम् अपामित्यपाम् त्वम् भगाः भगो नः न आहि आहि इरत्नम् रत्नमिषे इषे परिज्मेव परिज्मेव क्षजसि परिज्मेवेति परिज्मा इव क्षेसि दस्मवर्चाः दस्मवर्चा इति दस्मवर्चाः अग्ने मित्रः मित्रो न बृहतः बृहतऋतस्य ऋतस्यासि असि क्षत्ता क्षत्ता वामस्य वामस्य देव देवभूरेः भूरेरिति भूरेः सत्पहतिः सत्पहतिः श्रवसा सत्पहतिरिति सत्पहतिः शवासा हन्ति हन्ति वृत्रम् वृत्रमग्ने अग्ने विप्राः विप्रो विपनेः पनेर्भर्ति भर्तिवाजम् वाजमिति वाजम् यन्त्वम् त्वम् प्रचेतः प्रचेतर्दजात प्रचेतगिति प्रचेतः ऋतजात राजा ऋतजाते त्रिहतजात राजा सजोषा आह सजोषा नप्रा सजोषा इति सजोषा आह नप्रापाम् अपाम् हिनोषि हिनोषीति हिनोषि यस्ते ते सूनो सूनो सहसः सूनो इति सूनो सहसो गीर्भिः गीर्भिरुक्थैः गीर्भिरिति गीर्भिः उक्थैर्यज्ञैः यज्ञैर्मर्ताः मर्तो निषेधिम् निषेधिम् वेद्या निषेधिमिति निषेधिम् वेद्यानहट् आनलित्यानहट् विश्वंसः सते एव देवप्रति प्रतीव वारम् हरमग्ने अग्ने धत्ते धत्ते धान्यम् धान्या अम्पत्यादे पत्यादे वसव्यैः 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 तानृभ्यः नृभ्य आसौ उश्रवसा नृभ्यैति नृभ्यः आसौ उश्रवसा सौश्रवसा सुवीरा सुवीराग्ने सुवीरेति सुवीरा अग्ने सूनो सूनो सहसः सूनो इति सूनो सहसः पुष्यसे पुष्यसे धाः धा इति धाः वृणोषि यत् यच्छवासा शवासा भूरि भूरि पश्वः पश्वो वजाः वयो वृका आया रजे आरये जसूरजे जसूरज इति जसूरजे वद्मासूनो सूनो सहसः सूनो इति सूनो सहसो नः नो विहाजाः विहाजा अग्ने विहाजा इति विहाजाः
अग्ने तोकम् तोकम् तनायम् वाजी वाजिनाः नोदाः दा इति दाः विश्वाभिर्गीर्भिः गीर्भिरभिर्भिरिते गेभिः पूर्तिमस्याम् अस्याम् मदे एम शतहीमा सुवीराः अग्नायः यो मर्त्याः मर्त्यो दुवाः दुवोधिजम् जुजोष धीतिभिः भसन्नो नुषः प्रपूर्व्यः पूर्व्य इषम् पुरीतापासे अपासजित्यपासे अग्निरित् यद्धि हि प्रचेताः प्रचेता अग्निः प्रचेता इति प्रचेताः अग्निर्वेधस्तामः वेधस्तामऋषेः वेधस्तामयुते वेधः तमः ऋषिरितृषेः अग्निम् होतारमीळते ईळते यज्ञेषु मनोषो विशाः विष इति विशाः नानाहि यज्ञे अग्ने वासे अवासे स्पर्धन्ते राजाः राजो अर्यः अर्य इत्यर्यः पूर्वन्तो दस्यो मायवाः आयवो व्रतैः सीक्षन्तो अव्रतमित्यव्रतम् अग्निरप्सामृतीशहम् वीरम् ऋतिसहमित्यृतिसहम् वीरम् ददाति सत्पहतिम् सत्पतिम् यस्य त्रसन्ति तपासः शवासः सञ्चक्षि शत्रावः सञ्चक्षीति सञ्चक्षि शत्रावो भिजेति भिजा अग्निरिः विद्मना निदः निदो देवः देवो मर्तमुरुष्यतीत्युरुष्यति सह वा यस्य सह वेति सह वा यस्यावृहतः अवृहतो रयिर्वाजेषु वाजेष्ववृहतः अवृतजित्यवृहतः अच्छा नो मित्रमहो देवदेवानग्ने वोचस्सु मतिम् रोदस्योः वीः स्वस्तिम् सुक्षितिम् दिवोर्दिशो अंहंसुरितातहरे मतातहरे मतपापासातरेम इममूषु ऊङ्गित्यो सुबाः ओ अतिथिमुषर्बुधम् विश्वासाम् उषर्बुधमित्युषः बुधम् विश्वासाम् विशाम् पतिम् रञ्जसे गिरेते गिरा वेतीत् यद्दिवः दिवो जनुषागत् कच्चित् चिदाशुचिः आशुचिः शुचिर्ज्योक्चित् चिदत्ति अत्तिगर्भाः गर्भो यदच्युतम् अच्युतमित्यच्युतम् मित्रान्न नयम् यम् सुधीतम् भृगावः सुधीतमिति सोद्धीतम् भृगावो दधुर्वनस्पतौ वनस्पतावीद्यम् ईड्यमूर्ध्वशो ओजिषम् ऊर्ध्वशो ओजिषमित्यूर्ध्वशो ओजिषम् सत्त्वम् त्वम् सुप्रीतो वीतः उव्ये सुप्रीत इति सुप्रीतः वीतः उव्ये अद्भुता वीतः उव्य इति वीतः उव्ये अद्भुत प्रशस्तिभिर्महयसे प्रशस्तिभिः महयसे दिवे दिवेते भजते दिवे सत्त्वम् त्वम् दक्षस्य वृकः अवृको वृतः वृतो भूः भूरर्यः अर्यः परस्यान्तरस्य तरुषः तरुष इति तरुषः राजः सूनो सहसः सूनो इति सूनो सहसो मर्त्येष्वाच्छर्दिः यच्छ वीतः उव्याय सप्रथः वीतः उव्याजेति वीतः उव्याज सप्रथो भरद्वाजाय सप्रथ इति सप्रथः भरद्वाजाय सप्रथः भरद्वाजायेति भरद्वाजाय सप्रथजते सप्रथः युतानम् वाह वो अतिथिम् स्वर्णरम्
स्वर्णरमग्निम् स्वर्णरमिति स्वाहानरम् अग्निम् होतारम् मनुषः मनोरस्वध्वरम् स्वध्वरमिति सुअध्वरम् विप्रन्न न द्युक्षवाचसम् सुरक्तिभिः द्युक्षवाचसमिति द्युक्षवाचसम् सुरक्तिभिर्हव्यवाहम् सुरक्तिभिरते सुरक्तिभिः हव्यवाहमरतिम् हव्यवाहमिति हव्यवाहम् हरतिम् देवमृञ्जसे रञ्जस इत्यञ्जसे पावकजायः यश्चितयन्त्या कृपा क्षामन्रुचे रुच उषसाः उषसो न भानुनेति भानुना तोर्वन्न न यामन्नेतशस्य एतशस्य नूरणे रण आयः यो घृणेन न तदृशानः तदृशानो अजराः अदरजित्यजराः अग्निमग्निम् वः अग्निम् वः समिधा दुवस्यत समिधेति साम्युधा दुवस्यत प्रियम् वः प्रियम् प्रियमिति प्रियम् वो अतिथिम् गृणीशनेति गृणीशने उपहवः वो गीर्भिरमृतम् गीर्भिरिति गेहिभिः अमृतम् विपासत देवः देवो देवेषु वनहते हि वार्यम् देवः देवो देवेषु वनहते हि हिनाः नो दुवाः दुव इति दुवाः समिद्धमग्निम् साम्युद्धम् अग्निम् समिधा गिरा समिधेति साम्युधा गिरा गृह्णे गृणे शुचिम् पावकम् पुरो अध्वरे ध्रुवमिति ध्रुवम् विप्रम् होरारम् पुरुवारमद्रुहम् पुरुवारमिति पुरुवारम् अद्रुहम् कविम् सुम्नैरीमहे जातवेदसमिति जातवेदसम् त्वाम् दूतमग्ने अमृतम् युगे युगे हव्यवाहम् युगे योगयति युगे हव्यवाहम् तधिरे हव्यवाहमिति हव्यवाहम् तधिरे वायुमेड्यम् देवासश्च मर्ता आसश्च जागृह्विम् विभुम् विभुमिति विष्पतिम् नमसादि सेदिरे इति सेदिरे विभूषन्नग्ने विभूषन्निति विभूषन् अग्नौ उभया अनुव्रता दूतो देवानाम् रजासी इति रजसि समीयसे ईजस इति ईजसे यत्ते धीतिम् सुमतिमा आवृणीमहे सुमतिमिति सुमतिम् आवृणीमः यत्या आवृणीमहे स्मानः न स्त्रिवरोऽथः शिवः त्रिवरोऽथजिति त्रिवरोऽथः शिवो भवेति भव तम् सुप्रदेकम् सुदृशमिति सुप्रदेकम् सुदृशम् सुदृशमिति सुदृशम् स्वञ्चमविद्वांसः स्वञ्चमिति सुअञ्चम् अविद्वांसो विदुष्टहरम् सपेम विदुस्तारमिति विदुहतारम् सपेमेति सपेम स यक्षद्विश्वा वयुनानि विद्वान् प्रहव्यमग्निः अग्निरमृतेषु वोचदिति वोचत् तमग्ने पास्युत उत तम् वर्षियः यस्ते आनट्कवये शूरधीतिमिति धीतिम् यज्ञस्य वा निषेधिम् निषेधिमिति निषेधिम्
वोदीतिम् उदीतिम् वा उदीतिमित्युत इहितिम् वातं तमित् यत्र नक्षि ऋणक्षि शवासा शवासोत उत राजा राजेति राजा त्वमग्ने अग्ने मनुष्यतः मनुष्यतोनि निपाहि पाहि त्वम् त्वमोनः ॐ यत्यो नः सहसावन्नवद्यात् सहसावन्निति सहसावन् अवद्यादित्यावद्यात् सन्त्वा ताध्वस्मन्वत् ध्वस्मन्वदभिध्वस्मन्वदिति ध्वस्मन्वत् अभ्येतु एतु पाथाः पाथः सं रजिः रजस्पृहजायाः स्पृहजायः सहस्री सहस्रीति सहस्री अग्निर्होता होता गृहपातिः गृहपातिः सह गृहपातिरिति गृहपातिः स राजा राजा विश्वा वेद वेदजनीमा जनीमा जातवेदाः जातवेदा इति जातवेदाः देवानामुत उतयः यो मर्त्यानां यदिष्ठः यदिष्ठः सः स प्रयजताम् यजतामृता वा ऋतवेत्कृत वा अग्ने यदद्य अद्य विशो अध्वरस्य होतः होतः पावकशोचे होतरिति होतः पावकशोचे वेः पावकशोच इति पावकशोचे वेष्ट्वम् त्वम् हि यज्वा यज्वेति यज्वा ऋतायः जासि यजासि महिला वियत् यद्भूः भूर्हव्या हव्यावः वह यविष्ठया याते ते अद्येत्यद्य अभिप्रजांसि प्रजांसि सुधीतानि हि सुधीतानीति सुधीतानि हि ख्यः ख्योनि नित्वा दधीत रोदासी रोदासी इति रोदहसि यजध्या इति यजध्ये अवानः नो मघवन्वाजः सातो मघवन्निति मघवन् वाजः सातावग्ने वाजः साताविति वाजः सातो अग्ने विश्वानि दुरितातारेम तवावा सातरेम अग्ने विश्वेभिः स्वनीकदेवैः स्वनीकेतिः सुअनीका देवैरूर्ना आवन्तम् प्रथमः ऊर्ना आवन्तमित्योर्ना आवन्तम् प्रथमः सीदयोनिमिति योनिम् कुलायिनम् घृतवन्तम् सवित्रे घृतवन्तमिति घृतवन्तम् सवित्रे यज्ञन्नय यजमानाय साध्विति साधु इममुद्यम् ॐ यत्यो अथर्ववदित्यथर्ववद् अग्निम् मन्थन्ति वेधसाः वेधसगिरे वेधसाः यमङ्कूयन्तमानयन् अङ्कुयन्तमित्यङ्कुयन्तम् आनयन् अनायन्नमोरम् श्याव्याभ्यजति श्याव्याभ्यः जनिष्वा देववीतये सर्वदा आता देववीतय इति देववीतये सर्वदा आता स्वस्तये सर्वदा तेति सर्वदा आता स्वस्तय इति स्वस्तये देवान् वक्ष्यमृतान् अमृता वृधाः तथा यज्ञम् ऋतवृथयत्कृतवृधाः यज्ञम् देवेषु विस्पृशः विस्पृशयते विस्पृशः वजवत्वा ॐ यत्यो त्वा गृहपते गृहपतयति गृहपते जनानामग्ने अकर्म समिधा बृहन्तम् समिधेति समिधा बृहन्तमिति बृहन्तम् अस्थूरिणाः नो गार्हपत्यानि सन्तु गार्हपत्यानीति गार्हपत्यानि सन्तु दिग्मेन नः नस्तेजासा
संशीषाधि शिशाधीति शिशाधि त्वमग्ने अग्ने यज्ञानां होता होता विश्वेषाम् विश्वेषां हितः हित इति हितः देवेभिर्मानुषे मानुषे जने जनगिरि जने सनाः नो मन्द्राभिरध्वरे अध्वरे जिह्वाभिः जिह्वाभिर्यजा यदा महः यते महः आदेवान् वक्ष्यक्षी च वेत्थाहि वेदः वेदो अध्वानः पतः पतश्च देवाञ्जसा अञ्जसेत्यञ्जसा अग्ने यज्ञेषु सुक्रतो इति सुक्रतो त्वामीळे अधद्विता भरतो वाजिभिः शुनम् वाजिभिरिति वाजिभिः शुनमिति शुनम् ईजे यज्ञेषु यज्ञियमिति यज्ञियम् त्वमिमा वार्या पुरुदिवोहदासाय सुन्वते दिवोहदासायेति दिवाहदासाय सुन्वत इति सुन्वते भरद्वाजाय दाशुषे भरद्वाजायेति भरद्वाजाय दाशुषजति दाशुषे त्वन्दूतः दूतो अमर्त्यः अमर्त्य आवाह महादैव्यम् दैव्यञ्जनम् जनमिति जनम् शृण्वन् विप्रस्य सुस्तुतिमिति सुस्तुतिम् त्वामग्ने स्वाध्यो ओमत्तासः स्वाध्या अयुति सुपाध्याः मत्तासो देववीतज इति देवावीतजे यज्ञेषु देवमीहृते ईरत इति ईहृते तव प्रयक्षि सन्तृशमुत सन्दृशमिति सान्तृशम् उत क्रतुम् सुदानवयति सुदानवः विश्वे जुषन्त कामिन इति कामिनाः त्वं होता मनुर्हितो वह्निः मनुर्हित इति मनोहितः वह्निरासा आसा विदुष्टहरः विदुस्तारजति विदुहतहरः अग्ने यक्षि दिवो विशाः विष इति विशाः अग्न आयाहि याहि वीतजे गृणानो हव्यदातज इति हव्यदातजे निहोता सत्सि बर्हिषीति बर्हिषि तन्त्वा समिद्भिरङ्गिरः समिद्भिरिति समिद्भिः अङ्गिरो घृतेन वर्धयामसीति वर्धयामसि बृहच्छोचाय विष्ठ्येति विष्ठ्य सनाः नः पृथुश्रवाय्यमच्छा देव विवाससेति विवासति बृहदग्ने सुवीर्यमिति सुवीर्यम् त्वामग्ने पुष्कारादधि अथर्वाणिः निरामन्थर अमन्थरेत्यामन्थर मूर्ध्नो विश्वस्य वाघतजति वाघताः तमुत्वा ओङ्गित्यो दध्यं ऋषिः पुत्रः पुत्र ईधे अथर्वन इत्यथर्वनः वृत्रहणम् वृत्रहणमिति वृत्रहणम् पुरन्दरमिति पुरन्दरम् तमुत्वा पाथ्यो वृषासम् समीधे दस्युहन्तममिति दस्युहन्तमम् धनञ्जयम् रणे धनञ्जयमिति धनञ्जयम् रणे इति रणे ये हि इह्यूषु ओङ्गित्यो सुप्रवाहणि ते अग्न इत्थेतराः इतरा गिराः गिर इति गिराः येभिर्वर्धासे वर्धास इन्दुभिरिति इन्दुभिः
यत्र क्व च ते मनः मनो दक्षम् दधसे दधत उत्तारमित्युदुत्तरम् तत्रासदाः सदः कृणवसे इति कृणवसे न हि ते पूर्तमक्षिपत् अक्षिपदित्यक्षिपत् भुवन्नेमानाम् वसो इति वसो अथा दुवो वनवसे इति वनवसे आग्निः अग्निरागामि भारतो वृत्रः पुरुचेतानः वृत्रहेति वृत्रः पुरुचेतानगिति पुरुचेतानः दिवो दासस्य सत्पादिः दिवो दासस्य दिवाः दासस्य सत्पादिरिति सत्पादिः स हि विश्वाति पार्थिवा रजिम् दाशन्महित्वनेति महित्वना मन्वन्नवातः अवातो अस्त्रिहृतः इत्यस्त्रिहृतः स प्रत्नवन्नवीयसा प्रत्नवदिति प्रत्नवद् नवीयसा अग्ने द्युम्नेन संयतेति संयता बृहत्तदन्थ भानुनेति भानुना प्रवाह सखायो अग्नये स्तोमै यज्ञम् च धृष्णुजेति धृष्णुजा अर्चगाय च वेधसे इति वेधसे स हि यः यो मानुषा युगा सीदद्धोता कविक्रातुरिति कविक्रातुः दूतश्च हव्यवाहनगिति हव्यवाहनः राजाना शुचिव्रतेति शुचिव्रता आदित्यान्मारुदङ्गनम् वसो इति वसो यक्षीह इह रोदासी इति रोदासी वस्वी ते अग्ने सन्दृष्टिरिषजते सन्दृष्टिरिति सान्दृष्टिः इषयते मर्त्याय इषयते ईशयते मर्त्यायेति मर्त्याय ऊर्जो नपातमृतस्य अमृतस्येत्यमृतस्य क्रत्वादाः दा अस्तु श्रेष्ठोऽद्य अद्यत्वा वन्वन् सुरेक्ना इति सुरेक्नाः मर्त आनाश सुवृत्तिमिति सुवृत्तिम् ते अग्ने त्वोता इषयन्तः त्वोता इति त्वा ऊताः इषयन्तो विश्ववायुः आजुरित्यायुः तरन्तो अर्यो अरातीर्वन्वन्तः वन्वन्तो अर्यो अरातीरित्यरातीः अग्निस्तिग्मेन शोचिषा यासद्विश्वम् न्या अत्रिणमित्यत्रिणम् अग्निर्नाः नो वनते रजमिति रजम् सुवीरमिति सुवीरम् रजिमाभार भरजातः वेदो विचर्षणे जातः वेद इति जातवेदः विचर्षणजति विचर्षणे जहि रक्षांसि सुक्रतो इति सुक्रतो तन्नाः नः पाह्यंहासः अंहासो जातः वेदो अघायतः जातः वेद इति जातवेदः अघयत इत्याघयतः रक्षानः नो ब्रह्मणस्कवे कवयति कवे योनाः नो अग्ने दुरेव आमर्ताः दुरेव इति एवाः आमर्ताः मर्तो वधाय दाशति तस्मान्नः
नः पाहि पाह्यं हासः अंहासजित्यं हासः त्वन्तं तन्देव देवजिह्वया जिह्वया परिबाधस्व बाधस्व दुष्कृतं दुःकृतमिति दुःकृतं मर्तो यः यो नाह नो जिघांसति जिघांसतीति जिघांसति भरद्वाजायतप्रथाः भरद्वाजायेति भरद्वाजाय सप्रथः शर्मा सप्रथ इति सप्रथाः शर्मा यच्छ सहन्त्येति सहन्त्य अग्ने परेण्यं वसु वस्विति वसु अग्निर्वृत्राणि वृत्राणि जङ्घनद्रवनस्युः द्रवनस्युर्विपञ्जया विपञ्जयेति विपञ्जया समिद्धः शुक्रः समिद्ध इति समिद्धः शुक्र आहूतः आहूतयत्याहूतः गर्भे मातुः मातुः पितुष्पिता पिता विद्युदानः विद्युदानो अक्षरे विद्युदानगते विद्युदानः अक्षरयत्यक्षरे सीदन् ऋतस्य योनिमा येत्या ब्रह्म प्रजावदाभार प्रजावदति प्रजावद आभार भरजातः वेदः जातः वेदो विदर्शने जातः वेद यदि जातः वेदः विदर्शन यदि विदर्शने अग्ने यद्दीदजात् दीदयद्दिवि दिवीति दिवि उपत्वा रन्वसन्दृशं प्रजस्वन्तः रन्वसन्दृशमिति रन्वसन्दृशं प्रजस्वन्तः सहकृतेति सहकृत अग्ने ससृज्महे गिराः गिर इति गिराः छायामीव घृणेः छायामिवेति छायामीव घृणेरगन्म अगन्म शर्मा ते वयमिति वयम् अग्ने हिरण्यसन्दृशः इति हिरण्यसन्दृशः य उग्रैव शर्यः उग्र इवेत्युग्रः इव शर्यः दिक्मशङ्गः शर्यहेति शर्यः दिक्मशङ्गो न दिक्मशङ्गयति दिक्मशङ्गः नवंसगः वंसग इति वंसगः अग्ने पुराः पुरो रुरोचिथा रुरोचिथेति रुरोचिथा आयं यं हस्तेन न खादिनं शिशुं जातन्न न बिभ्रतेति बिभ्राति विषामग्निं स्वध्वरमिति स्वध्वरं प्रदेवं देववीतये भरत देववीतज इति देववीतये भरता वसुवित्तममिति वसुवित्तमम् स्वे योनौ निशीदतु सीदत्विति सीदतु आजातं जातवेदसि प्रियं जातवेदसीति जातवेदसि प्रियं शिशीतातिथिमित्यतिथिं स्योन आगृहपातिम् गृहपातिमिति गृहपहतिम् अग्ने युक्ष्वा हि ये तवाश्वासः अश्वासो देवसाधवाः साधव इति साधवाः परं वहन्ति मन्यव इति मन्यवे अच्छानः नो याहि याह्यावाह आवाह वहाभि प्रजांसि वीतये इति वीतये आदेवान् सोमा वीतये उदग्ने अग्ने भारतद्युमत् द्युमदस्रेण द्युमद्युमत् अजस्रेण दविद्युतत् शोचावि विभाहि बाह्यजर अजरेत्यजर वीतीयः यो देवं मर्ताः मर्तो ईडीताध्वरे हविष्मानिति हविष्मान् होतारं सत्येजं रोदस्योः सत्येजमिति सत्ययजं रोदस्योरुत्तानहस्तः उत्तानहस्तो नमसा उत्तानहस्त इत्युत्तानहस्तः
नमसा विवासेत् आविवासेत् विवासेदिति विवासेत् आते अग्नर्चा हविर्हृदा तष्टं भरामसि ते भरामसि ते भवन्तु उक्षणा ऋषभासो वशा उदेत्युत अग्निं देवासो अग्रियमिन्धते वृत्रहन्तममिति वृत्रहन्तमं येनावसूनि वसून्याभृता आभृतेत्याभृता दृढा रक्षांसि वाजिनेति वाजिना हरिः ओम् इति चतुर्थाष्टके पंचमोऽध्यायः। ஸ்ரீ குருப்யோ நமஹ. ஸ்ரீ ஆச்சாரியர்களுடைய பரிபூர்ண அனுகிரகத்தோடு இந்த ஆஸ்திக தர்மம் என்றுதான் இந்த ஸ்தாபனமானது ஆஸ்திக மகாஜனங்கள் அனைவருக்கும் பலவிதமான சத்காரியங்களில் ஈடுபடும்படியாக பிரேரணை பண்ணி வருது. அந்த ரீதியில் முக்கியமாக நமக்கு சந்தியாவந்தனமானது ரொம்ப முக்கியமானது. ஸ்ரீ ஆச்சாரியருடைய உத்தரவின் பேரில் திராவிட சம்பிரதாயம் தமிழ் சமஸ்கிருதம் மலையாள மொழிகளிலும், ஆந்திர சம்பிரதாயம் தமிழ் சமஸ்கிருதம் தெலுங்கு லிபிகளிலும் இந்த புஸ்தகமானது வெளியிடப்பட்டுள்ளது. மேலும் இந்த கர்மாக்களை செய்வதற்கு பஞ்சாங்கம் மிகவும் முக்கியமானது. அந்த பஞ்சாங்கமானது வாக்கிய முறைகளிலும் திருக்கணித முறைகளிலும் கணிக்கப்பட்டு பாரம்பரியமாக வருகிறது. அது நாம் இருக்கும் இடத்தின் சூரிய உதயத்தை மையமாக கொண்டோ அல்லது சமீபத்திய இடத்தின் சூரிய உதயத்தை மையமாக கொண்டோ கணிக்கப்பட்டு இருந்தால்தான் சரியான ஒரு அது கணிதமானது பூர்ணமாக இருக்கும் என்பதனால் நமது ஆஸ்திக தர்மம் பப்ளிகேஷன் மூலமாக இந்தியாவின் முக்கிய நகரங்களான சென்னை, மும்பை, டெல்லி, கல்கத்தா, பெங்களூர், ஹைதராபாத் மற்றும் கோயம்புத்தூர், மதுரை, தஞ்சாவூர் போன்ற நகரங்களுக்கும் சேர்த்தும் 9 இடங்களுக்காக இந்த பஞ்சாங்கம் அளிக்கப்பட்டு கடைகளிலும் ஸ்தாபனங்களிலும் மட்டங்களிலும் மேலும் நேரடியாகவும் விற்பனை செய்து வருகிறோம். அனைவரும் அதனை பெற்று கர்மாக்களை சரிவர செய்யுமாறு கேட்டுக்கொள்கிறோம். அனைவரும் ஆஸ்திக தர்மம் .org என்னும் இணையதளத்தின் மூலமாக நாம் அதில் இருக்கக்கூடியதான விஷயங்களை பெற்றுக்கொண்டு மேலும் சந்தேகங்கள் இதற்கு 9940100056 என்ற நம்பருக்கு வாய்ஸ் மெசேஜ் செய்து வாட்ஸ்அப் மூலமாக வாய்ஸ் மெசேஜ் செய்து தங்களுடைய சந்தேகங்களை போக்கிக் கொண்டு இந்த இணையதளத்தின் மூலமாக வெளியிடப்பட்டுள்ள ஆவணிவட்ட சங்கல்பம், தர்ப்பண சங்கல்பங்கள், விரத பூஜா சங்கல்பங்களையும் பெற்று அனைவரும் கர்மாக்களை செய்வோம், பலனை அடைவோம், பிறவி பயனை அடைவோமாக. ஹரஹர சங்கர, ஜெய் ஜெய் சங்கரா.